ఆఫ్ ద డైలీ రిచువల్ ఆఫ్ ద భారత సమాజ టూ హెల్ప్ యూ విత్ ద కరెక్ట్ ప్రొనౌన్సియేషన్ అండ్ ఇంటోనేశన్ హిచ్ ఇస్ ఎసెన్షియల్ హరి ఓ అపవిత్ర సర్వాస్థా గతో ఎస్మరే పుండరీకాక్ష शुचिः ॐ सूर्यश्च मामल्युश्च मल्युपतयश्च मल्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यद्रात्र्या पापमकार्षम् मनसा वाचा हस्ताभ्याम् पद्भ्याम् उदरेण शिष्णा रात्रिस्तदवलुम्पतु यत्किञ्च दुरितम् मयि इदमहम् माममृतयोनौ सूर्ये ज्योतिषि जुहोमि स्वाहा ॐ आगमार्थम् तु देवानाम् गमनार्थं तु रक्षसाम् कुर्वे घण्टारवम् तत्र देवताह्वानलाञ्छनम् अपसर्पन्तु ते भूता ये भूता भूमिशंसिताः ये भूता ते गच्छन्तु शिवाज्ञया अपक्रामन्तु भूतानि पिशाचास् सर्वतो दिशम् सर्वेषामविरोधेन ब्रह्मकर्म समारभे ॐ भूर्भुवसु वः ॐ येन देवाः पवित्रेण आत्मानम् पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु प्राजापत्यं पवित्रम् शतोद्यामम् हिरण्मयम् तेन ब्रह्मविदो वयम् पूतम् ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमः स्वस्त्या वरुणः यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् पो ज्योतिरसोमृतम् ब्रह्म भूर्भुवस्सु वरोम् ॐ भूर्भुवस्सु वः ॐ चत्वारिशृङ्गा त्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभो रोरवीति महो देवो मर्त्याम् आविवेश एष हि देवः प्रदिशो नु सर्वाः पूर्वो हि जातः स उगर्भे अन्तः स विजायमानः स जनिष्यमाणः प्रत्यङ्मुखास्तिष्ठति सर्वतो मुखः ॐ अग्नये स्वाहा अग्नय इदम् ॐ सूर्याय स्वाहा सूर्यायेदं न मम ॐ प्रजापतये स्वाहा प्रजापतय इदं न मम ॐ अग्नेनय अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठां ते नम उक्तिं विधेम मित्रस्य चर्षणि धृतश्रवो देवस्य सानसिं सत्यं चित्रश्रवस्तमं मित्रो जना यातयति प्रजानन् मित्रोदाधारपृथिवीमुतद्याम् मित्रकृष्टिरनिमिषाभिचष्ट सत्यायहव्यम् घृतवद्विधेम प्रसमित्रमर्तो अस्तु प्रयस्वान् यस्त आदित्य शिक्षतिव्रतेन न हन्यते न जीयते त्वोतो नैनमम् हो अश्नोत्यन्तितो न दूरात् ः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः सुवरोम् ॐ जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत् प्रण आयूं ॐ आपोहिष्ठा भुवस्तान ऊजे दधातन महेरणाय चक्षसे यो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरं गमाम वो यस्य क्षयाय जिन्वथ आपो जनयथा च नः ॐ आपो वा इदगं सर्वं विश्वाभूतान्यापः प्राणव आपः पशव आपोन्नमापो सम्राडापो विराडापस् स्वराडापश्चां श्यापो ज्योतिंश्यापो यजुंश्यापस् सत्यमापस् सर्वा देवता आपो भूर्भुवसुवराप ॐ इमं मे वरुणश्रुधि हवमद्या च मृडय त्वामवस्युराचके तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह स मान आयुः प्रमोषीः चिद्धिते विशो यथा प्रदेव वरुणव्रतम् मिनीमसि द्यविद्यवि यत्किञ्चेदम् वरुणदैव्ये जनेभिद्रोहम् मनुष्याश्चरामसि अचित्ति यत्तव धर्मायुयोऽपि म मानस् तस्मादेन सो देवरीरिषः हितवासो यद्रिरिपूर्णदिवि यद्वाघा सत्यमुत यन्न विद्म सर्वताविश्य शिथिरेव देवाथा ते स्याम वरुणप्रिया सह ॐ प्राणापान व्यानोदान समानामे शुद्ध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासं स्वाहा ॐ पृथिव्यतेजो वाय्वाकाशा मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा वी भूयासं स्वाहा ॐ शब्दस्पर्शरूपरसगन्धा मे शुध्यन्तां ज्योतिरहं विरजाविपाप्मा वी भूयासं स्वाहा ॐ मनोवाक्काय कर्माणि मे शुद्ध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासं स्वाहा ॐ अन्नमय प्राणमय मनोमय विज्ञानमय आनन्दमया मे शुद्ध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासम् स्वाहा ॐ आत्मा मे शुद्ध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासम् स्वाहा ॐ अन्तरात्मा मे शुद्ध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासं स्वाहा परमात्मा मे शुद्ध्यन्ताम् ज्योतिरहम् विपाप्मा भूयासं स्वाहा ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापूज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः ॐ आसत्येन रजसावर्तमानो निवेशयन् अमृतम् मर्त्यम् च हिरण्ययेन सवितारथेना देवो याति भुवना विपश्यन् उद्वयम् तमसः परिपश्यन्तो ज्योतिरुत्तरम् देवम् देवत्रासूर्य अगन्मज्योतिरुत्तमम् उदुत्यम् जातवेदसम् देवम् वहन्ति केतवः दृशे विश्वाय सूर्यम् चित्रम् देवानाम् उदगादनीकम् चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगम् सूर्य आत्मा जगतस्तस्थुषश्च ॐ आर्द्रम् ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहम् माम् जुहोमे स्वाहा ॐ भू भु, ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भवस्सुवरोम् ॐ सहस्रशीर्षा पुरुषः सहस्राक्षस् सहस्रपात् स भूमिम् विश्वतोऽवृत्वा अत्यतिष्टदशाङ्गुलम् पुरुषये वेदम् सर्वम् यद्भूतम् यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायांश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि ॐ तद्विष्णोः परमम् पदम् सदा पश्यन्ति सूरयः दिवीव चक्षुराततम् तद्विप्रासो विपन्यवो जागृवांस समिल्धते विष्णोर्यड् परमम् पदम् ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवम् अक्षरम् परमम् पदम् विश्वतः परमम् नित्यम् विश्वम् नारायणम् हरिम् विश्वमेवेदम् पुरुष तद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरयम् शाश्वतम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणः परम् ब्रह्म तत्त्वम् नारायणः परः नारायणः परो ज्योतिर् आत्मा नारायणः परः नारायणः परो ध्याता ध्यानम् नारायणः परः यत् च किञ्चिज्जगत् सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविम् समुद्रे तम् विश्वशम्भुवम् स ब्रह्मा सशिव स हरिसेन्द्रः सोऽक्षरः ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ओम् तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायाम् विश्वमूर्तिषु त्वम् यज्ञस्त्वम् वशष्कारस्त्वम् इन्द्रस्त्वम् रुद्रस्त्वम् विष्णुस्त्वम् ब्रह्मा त्वम् प्रजापतिः त्वम् तदाप आपो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवस्सुवरोम् ओम् मृतगम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गळम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमः ॐ भूर्भुवसु ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् देवसवितः प्रसुव सत्यम् त्वर्तेन परिषिञ्चामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ब्रह्मणे स्वाहा ॐ ब्रह्मणि मत्मामृतत्वाय भूर्भुवस्सुवरो ॐ रुद्ध्या स्महव्यैर्नमसोपसद्य मित्रम् देवम् मित्रधेयम् नो अस्तु अनुराधान् हविषा वर्धयन्तः शतम् जीवेम शरदः वीराः ॐ तच्छं यौरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ शान्ति। सर्वे वै सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु न कश्चिद् दुःखभाग् भवेत् ॐ शान्ति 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 ॐ तत्सद्ब्रह्मार्पणमस्तु